अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। उत्तराखण्डस्थितयोः धराली हर्षिलस्थलयोः जातायाः मेघस्फोटदुर्घटनायाः अनन्तरं तत्र युद्धस्तरे अस्ति प्रवर्तमानं सहायताभियानं। सकलानि अपि प्रतीकारमोचनबलानि सहायताकार्ये सन्ति संलग्नानि। आगामि होरात्रयं यावत् दुर्घटनास्थलयोः नारङ्गवर्णीया सञ्चेतना अस्ति प्रकाशिता। उत्तराखण्ड मुख्यमंत्री धामी इत्यसौ अद्य प्रभावितस्थलानां कुर्यात् सर्वेक्षणं। धरालीस्थले साम्प्रतं यावत् 80 जनाः परित्राताः। नवसैन्यकर्मिणः तत्र विलुप्ताः इति आशङ्क्यते। साहाय्योद्धाराभियानार्थं 20 कोटि रूप्यकाणाम् अभिस्वीकृतिः। प्रधानमंत्री नरेंद्र मोदी अद्य कर्तव्यभवनस्य कुर्यात् उद्घाटनं। सुविधाभिः सम्बलितं कर्तव्यभवनमेतत् आधुनिकशासनेन सम्बद्धानाम् आधारभूतसंरचनानां भविष्यति प्रतीकभूतम्। लोकसभायां विधेयकत्रयं, राज्यसभायां च विधेयकद्वयमालक्ष्य चर्चा। विपक्षस्य कोलाहलकारणेन अनेकेषां विधेयककार्याणां भविष्यं प्रतीक्षारतम्। आरबीआई इत्येतस्य अध्यक्षः अद्य मौद्रिकनीतिसमितेः समीक्षायाः निर्णयानां कुर्यात् घोषणाम्। भारतीय रिजर्व बैंकस्य मौद्रिकनीतिसमितेः मन्त्रणा ऑगस्ट मासस्य 4 दिनाङ्के आसीत् समारब्धा। गाजास्थलमालक्ष्य अधिकारपक्षे इस्राएल देशस्य सेना वरिष्ठान् सैन्याधिकारिणः मिलितवान्। नेतन्याहू इत्यसौ 22 मासतः प्रवर्तमानाय युद्धाय रचितं गता नवा रणनीतिः। अथ वार्ताः विस्तृतीकृताः। उत्तराखण्ड राज्यस्य भटवाड़ी क्षेत्रस्य धराली ग्रामे अथ हर्षिल इत्यत्र मेघस्फोटस्य विनाशकारिण्याः घटनायाः अनन्तरं प्रशासनं, स्वास्थ्यविभागः च तीव्रगत्या साहाय्योद्धारकार्याणि समाचरति। व्रणितानां चिकित्सार्थं समुचिता व्यवस्था तत्र क्रियमाणा अस्ति। राज्यप्रशासनेन तावत् आपन्मोचननिधेः सर्वविधसहायतायै 20 कोटिमितः धनराशिः प्रदत्तः अस्ति। आईटीबीपी, एनडीआरएफ, एसडीआरएफ इत्येतानि दलानि सहायताकार्ये अनवरतं तत्र संलग्नानि सन्ति। प्राप्तायाः सूचनायाः अनुसारेण आगामिनि होरात्रयं यावत् तत्र नारङ्गवर्णीया सञ्चेतना प्रकाशिता अस्ति। तत्रैव उत्तराखण्ड मुख्यमंत्री धामी इत्यसौ अद्य प्रभावितस्थलानां सर्वेक्षणं कुर्यात्। अवधानयोग्यमस्ति यत् धराली क्षेत्रे साम्प्रतं यावत् प्रायः 80 संख्याकाः जनाः परित्राताः सन्ति। सहायताक्रमे तत्र 9 सैन्यकर्मिणः लुप्ताः इति आशङ्क्यमानम् अस्ति। प्रधानमंत्री नरेंद्र मोदी अद्य दिल्ली स्थिते कर्तव्यपथे निर्मितं कर्तव्यभवनम् उद्घाटयेत्। एतत् कर्तव्यभवनं केन्द्रप्रशासनस्य सेंट्रल विस्टा इत्येतस्याः परियोजनायाः महत्त्वपूर्णभागत्वेन अस्ति। एतत् परियोजनापरं भवनं प्राशासनिकदक्षता, नवाचार, पारदर्शिता दिशि ऐतिहासिकपदक्रमत्वेन कथ्यते। 1.5 वर्गमीटर मिते परिव्याप्ते क्षेत्रे निर्मितम् एतत् अत्याधुनिकं भवनं सप्ततलीयमस्ति। तावत् केन्द्रीय मंत्री मनोहर लालः उक्तवान् यत् एतस्य भवनस्य उद्देश्यं प्राशासनिकप्रक्रियाणां सुनिश्चयनम् अस्ति इति। भारतयात्रारतस्य फिलीपीन्स् राष्ट्रपतेः फर्डिनेंड रोमुआल्डेज मार्कोस जूनियर इत्येतस्य ह्यः राष्ट्रपतिभवने औपचारिकं स्वागतम् अभवत्। एतस्मिन् अवधौ राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या अथ प्रधानमंत्री नरेंद्र मोदी च उपस्थितौ आस्ताम्। फिलीपीन्स् राष्ट्रपतिना तत्र उक्तं यत् एषा यात्रा देशयोः मिथः नूतनयुगं समारभेत। एतः प्रभृति अन्येषु क्षेत्रेषु अपि परस्परं सहयोगः वर्धेत इति। नवदिल्ली स्थिते हैदराबाद हाउस इत्यत्र प्रधानमन्त्रिणः नरेंद्र मोदिनः अथ फिलीपीन्स् राष्ट्रपतेः मार्कोस इत्येतस्य च मिथः वार्ता अभवत्। अवधानयोग्यं यत् एषा हि यात्रा भारत फिलीपीन्स् देशयोः राजनयसम्बन्धानां
वर्षाणां पूर्त्यवसरे उपकल्पिता अस्ति। उभयोः देशयोः मिथः सम्बन्धान् इतोपि दृढान् कर्तुम् अनेकेषु विषयेषु तत्र सहमतिः संवृत्ता। परस्परं सहयोगवर्धनार्थं नवविंशत्यधिक-द्विसहस्रतमवर्षं यावत् कार्याचरणपरं प्रपत्रं तत्र उपस्थापितं गतं। सेनयोः मिथः समयत्रये हस्ताक्षराणि अभवन्। एतेन सहैव विज्ञानप्रविधि, आङ्किकीयतन्त्र, अन्तरिक्ष, सामरिकसुरक्षा, सांस्कृतिकादानप्रदान इत्येतेषु क्षेत्रेषु परस्परं सहयोगपरे ज्ञापने हस्ताक्षराणि जातानि। पर्यटनक्षेत्रवर्धनार्थम् अपि सहमतिः तत्रैव सञ्जाता। प्रधानमन्त्री तत्र देशयोः मिथः रणनीतिकसहभागितायां प्रसन्नताम् अभिव्यक्तवान्। आज हमने अपने संबंधों को स्ट्रैटेजिक पार्टनरशिप का दर्जा देने का निर्णय लिया है। इस पार्टनरशिप के पोटेंशियल को परिणामों में परिवर्तित करने के लिए एक व्यापक एक्शन प्लान भी बनाया गया है। हमारा बायलैटरल ट्रेड निरंतर बढ़ रहा है और $3 बिलियन का आंकड़ा पार कर चुका है। इसे और मजबूत करने के लिए इंडिया आसियान फ्री ट्रेड एग्रीमेंट के रिव्यू को जल्द से जल्द पूरा करना हमारी प्राथमिकता है। साथ ही हमने द्विपक्षीय प्रेफरेंशियल ट्रेड एग्रीमेंट की दिशा में काम करने का फैसला भी किया है। इंफॉर्मेशन एंड डिजिटल टेक्नोलॉजी, स्वास्थ्य, ऑटोमोबाइल्स, इंफ्रास्ट्रक्चर, मिनरल्स, हर सेक्टर में हमारी कंपनियां सक्रिय रूप से काम कर रही हैं। विज्ञान और टेक्निक के क्षेत्र में वायरोलॉजी से लेकर एआई और एडिटिव मैन्युफैक्चरिंग तक जॉइंट रिसर्च चल रही है। आज संपन्न हुए साइंस एंड टेक्नोलॉजी कोऑपरेशन प्लान से इसमें और गति आएगी। फिलीपीन्स राष्ट्रपतिः महात्मा गान्धीवर्यस्य समाधिस्थले राजघट्टे श्रद्धासुमनानि अर्पितवान्। एतस्मिन् अवसरे राजघट्टसमित्या महात्मा गान्धीवर्याधृतं साहित्यं, महात्मा गान्धीवर्यस्य प्रतिमा अथ अन्योपायनानि अपि राष्ट्रपतिवर्याय उपायनीकृतानि। कांग्रेस दलस्य नेता राहुल गान्धी अद्य एकस्मिन् मानहानिप्रकरणे झारखण्डराज्यस्य चाईबासास्थिते न्यायालये उपस्थितः स्यात्। चाईबासास्थलस्य कश्चन निवासी 2018-तमे वर्षे जुलाई मासस्य 9 दिनाङ्के राहुल गान्धेः विरोधे परिदेवनां पञ्जीकृतवान् आसीत्। परिदेवनानुगुणं कांग्रेस दलीयाधिवेशने भाजपादलस्य राष्ट्रीय अध्यक्षम् अमितशाहं विरुध्य राहुल गान्धेः उपरि अपमानजनकवक्तव्यप्रकाशनपरः आरोपः आसीत्। एतस्मिन् प्रकरणे राहुल गान्धेः अधिवक्ता न्यायालये आवेदनं कृत्वा व्यक्तिगतरूपेण राहुल गान्धेः उपस्थितेः मुक्तिम् अभियाचितवान् आसीत्, परं तदीया मुक्तिपरा एषा अभियाचना न्यायालयेन निराकृता। पश्चिमबङ्गालराज्ये नेतृप्रतिपक्षस्य सुवेन्दु अधिकारिणः समूहमालक्ष्य हिंस्रघटना जाता। एतदनु कूचबिहारजनपदे मङ्गलवासरे तृणमूल कांग्रेस इत्येतस्य दलस्य कार्यकर्तारः सुवेन्दु अधिकारिणः याने आक्रमणं कृतवन्तः। एतां दुर्घटनामालक्ष्य सुवेन्दु अधिकारी कथितवान् यत् हिंसाचारे संलिप्ताः सर्वे अपि जनाः बाङ्ग्लादेशस्य इस्लामधर्मावलम्बिनः आसन् इति। संसदः प्रावृट्सत्रं समाचर्यमाणमस्ति। अद्य उभयोः सदनयोः अनेकानि महत्त्वपूर्णानि विधेयकानि चर्चार्थम् अभ्युपगमनार्थं च उपस्थापितानि भवेयुः। एतदनु लोकसभायां 3 विधेयकानि अथ राज्यसभायां विधेयकद्वयं सूचीबद्धानि सन्ति। तावत् लोकसभायां वाणिज्योपोतपरिवहनविधेयकं, राष्ट्रियखेलशासनविधेयकम् अथ राष्ट्रियडोपिङ्ग्रोधिसम्बद्धं संशोधनविधेयकमुपस्थापितं स्यात्। तत्रैव राज्यसभायाम् अद्य समुद्रद्वारा वस्तुवाहि विधेयकम् अथ तटीयपोतपरिवहन विधेयकं चर्चार्थं सूचीबद्धे स्तः।
एतेन सहैव उभयोः सदनयोः वित्तमन्त्रिपदासीना निर्मला सीतारामन्वर्या मणिपुरे प्रवर्तमानं वित्तवर्षमधिकृत्य अर्थसङ्कल्पपत्रसम्बद्धानां व्ययादीनां विवरणं प्रकाशयेत्। तत्रैव अन्यैः महत्त्वपूर्णविधायिकार्यैः सममेव प्रश्नकालावधौ द्वयोः सदनयोः विभिन्नमन्त्रालयैः परिपृच्छा आचरिष्यते इति। RBI इत्येतेन भारतीय रिजर्व बैंकेन प्रवर्तमान वित्तवर्षस्य तृतीयमौद्रिकनीतेः घोषणा अद्य क्रियेत। अवधेयं यत् मौद्रिकनीतिसमितेः मन्त्रणा ऑगस्ट मासस्य 4 दिनाङ्कतः समारब्धा आसीत्। एतस्याः मन्त्रणायाः एव परिणामानां घोषणा अद्य प्रकाशिता भवेत्। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्। जिंदगी एक गणित है और भविष्य एक कैलकुलेशन। आपके चारों तरफ तैरती हुई खबरें एक मकड़जाल की तरह हैं। देखते तो